श्रीललिता अष्टोत्तरशतनामावलिः। ॐ ऐं ह्रीं श्रीं रजताचलशृङ्गारमध्यस्थायै नमः। ॐ ऐं ह्रीं श्रीं हिमाचलमहावंशपावनायै नमः। ॐ ऐं ह्रीं श्रीं शङ्करार्धाङ्गसौन्दर्यशरीरायै नमः। ॐ ऐं ह्रीं श्रीं लसन्मरकतस्वच्छविग्रहायै नमो नमः। ॐ ऐं ह्रीं श्रीं महातिशयसौन्दर्यलावण्यायै नमः। ॐ ऐं ह्रीं श्रीं शशाङ्कशेखरप्राणवल्लभायै नमः। ॐ ऐं ह्रीं श्रीं सदा पञ्चदशात्मैक्यस्वरूपायै नमः। ॐ ऐं ह्रीं श्रीं वज्रमाणिक्यकनककिरीटायै नमः। ॐ ऐं ह्रीं श्रीं कस्तूरीतिलकोल्लासिनिटलायै नमः। ॐ ऐं ह्रीं श्रीं भस्मरेखाङ्कितलसन्मकुटायै नमः। ॐ ऐं ह्रीं श्रीं विकचाम्बोरुहदललोचनायै नमः। ॐ ऐं ह्रीं श्रीं शरच्चाम्पेयपुष्पाभनासिकायै नमः। ॐ ऐं ह्रीं श्रीं लसत्काञ्चनताटङ्कयुगलायै नमः। ॐ ऐं ह्रीं श्रीं मणिदर्पणसङ्काशकपोलायै नमः। ॐ ऐं ह्रीं श्रीं ताम्बूलपूरितस्मेरवदनायै नमः। ॐ ऐं ह्रीं श्रीं सुपक्वदाडिमीबीजरदनायै नमः। ॐ ऐं ह्रीं श्रीं कम्बुपूगसमच्चायकन्धरायै नमः। ॐ ऐं ह्रीं श्रीं स्थूलमुक्ताफलोदारसुहारायै नमः। ॐ ऐं ह्रीं श्रीं गिरीशबद्धमाङ्गल्यमङ्गलायै नमः। ॐ ऐं ह्रीं श्रीं पद्मपाशाङ्कुशलसत्कराब्जायै नमः। ॐ ऐं ह्रीं श्रीं पद्मकैरवमन्दारसुमालिन्यै नमः। ॐ ऐं ह्रीं श्रीं सुवर्णकुम्भयुग्माभसुकुचायै नमः। ॐ ऐं ह्रीं श्रीं रमणीयचतुर्बाहुसंयुक्तायै नमः। ॐ ऐं ह्रीं श्रीं कनकाङ्गदकेयूरभूषितायै नमः। ॐ ऐं ह्रीं श्रीं बृहत्सौवर्णसौन्दर्यवसनायै नमः। ॐ ऐं ह्रीं श्रीं बृहन्नितम्बविलसज्जगनायै नमः। ॐ ऐं ह्रीं श्रीं सौभाग्यजातशृङ्गारमध्यमायै नमः। ॐ ऐं ह्रीं श्रीं दिव्यभूषणसन्दोहरञ्जितायै नमः। ॐ ऐं ह्रीं श्रीं पारिजातगुणाधिक्यपदाब्जायै नमः। ॐ ऐं ह्रीं श्रीं सुपद्मरागसङ्कासचरणायै नमः। ॐ ऐं ह्रीं श्रीं कामकोटिमहापद्मपीठस्थायै नमः। ॐ ऐं ह्रीं श्रीं श्रीकण्ठनेत्रकुमुदचन्द्रिकायै नमः। ॐ ऐं ह्रीं श्रीं शचामररमावाणिविराजितायै नमः। ॐ ऐं ह्रीं श्रीं भक्तरक्षणदाक्षिण्यकटाक्षायै नमः। ॐ ऐं ह्रीं श्रीं भूतेशालिङ्गनोद्भूतपुलकाङ्ग्यै नमः। ॐ ऐं ह्रीं श्रीं अनङ्गजनकापाङ्गवीक्षणायै नमः। ॐ ऐं ह्रीं श्रीं ब्रह्मोपेन्द्रशिरोरत्नरञ्जितायै नमः। ॐ ऐं ह्रीं श्रीं शचीमुख्यामरवधूसेवितायै नमः। ॐ ऐं ह्रीं श्रीं लीलाकल्पितब्रह्माण्डमण्डलायै नमः। ॐ ऐं ह्रीं श्रीं अमृतादिमहाशक्तिसंवृतायै नमः। ॐ ऐं ह्रीं श्रीं एकातप्रतसाम्राज्यदायिकायै नमः। ॐ ऐं ह्रीं श्रीं सनकादिसमाराजपादुकायै नमः। ॐ ऐं ह्रीं श्रीं देवर्षिभिस्तूयमानवैभवायै नमः। ॐ ऐं ह्रीं श्रीं कलशोद्भवदुर्वासपूजितायै नमः। ॐ ऐं ह्रीं श्रीं मत्तेभवक्त्रषड्वक्त्रवत्सलायै नमः। ॐ ऐं ह्रीं श्रीं चक्रराजमहामन्त्रमध्यवर्त्यै नमः। ॐ ऐं ह्रीं श्रीं चिदग्निकुण्डसम्भूतसुदेहायै नमः। ॐ ऐं ह्रीं श्रीं शशाङ्ककण्डसंयुक्तमकुटायै नमः। ॐ ऐं ह्रीं श्रीं मत्तहंसवधूमन्दगमनायै नमः। ॐ ऐं ह्रीं श्रीं वन्दारुजनसन्दोहवन्दितायै नमः। ॐ ऐं ह्रीं श्रीं अन्तर्मुखजनानन्दफलदायै नमः। ॐ ऐं ह्रीं श्रीं प्रतिव्रताङ्गनाभीष्टफलदायै नमः। ॐ ऐं ह्रीं श्रीं अव्याजकरुणापूरपूरितायै नमः। ॐ ऐं ह्रीं श्रीं नितान्तसच्चिदानन्दसंयुक्तायै नमः। ॐ ऐं ह्रीं श्रीं सहस्रसूर्यसंयुक्तप्रकाशायै नमः। ॐ ऐं ह्रीं श्रीं रत्नचिन्तामणिगृहमध्यस्थायै नमः। ॐ ऐं ह्रीं श्रीं हानिवृद्धिगुणाधिक्यरहितायै नमः। ॐ ऐं ह्रीं श्रीं महापद्माटवीमध्यनिवासायै नमः।
ॐ ऐं ह्रीं श्रीं जाग्रत्स्वप्नसुषिप्तीनां साक्षिभूत्यै नमः। ॐ ऐं ह्रीं श्रीं महापापौघपापानां विनाशिन्यै नमः। ॐ ऐं ह्रीं श्रीं दुष्टभीतिमहाभीतिभञ्जनायै नमः। ॐ ऐं ह्रीं श्रीं समस्तदेवतनुजप्रेरकायै नमः। ॐ ऐं ह्रीं श्रीं समस्तहृदयाम्भोजनिलयायै नमः। ॐ ऐं ह्रीं श्रीं अनाहतमहापद्ममन्दिरायै नमः। ॐ ऐं ह्रीं श्रीं सहस्रारसरोजातवासितायै नमः। ॐ ऐं ह्रीं श्रीं पुनरावृत्तिरहितपुरस्तायै नमः। ॐ ऐं ह्रीं श्रीं वाणी गायत्री सावित्री सन्नुतायै नमः। ॐ ऐं ह्रीं श्रीं रमाभूमिसुताराज्यपदाब्जायै नमः। ॐ ऐं ह्रीं श्रीं लोपामुद्रार्चितश्रीमच्छरणायै नमः। ॐ ऐं ह्रीं श्रीं सहस्ररतिसौन्दर्यशरीरायै नमः। ॐ ऐं ह्रीं श्रीं भावनामात्रसन्तुष्टहृदयायै नमः। ॐ ऐं ह्रीं श्रीं सत्यसम्पूर्णविज्ञानसिद्धिदायै नमः। ॐ ऐं ह्रीं श्रीं श्रीलोचनकृतोल्लासफलदायै नमः। ॐ ऐं ह्रीं श्रीं श्रीसुधाब्धिमणिद्वीपाज्जगायै नमः। ॐ ऐं ह्रीं श्रीं दक्षाध्वरविनिर्भेदसाधनायै नमः। ॐ ऐं ह्रीं श्रीं श्रीनाथसोदरीभूतशोभितायै नमः। ॐ ऐं ह्रीं श्रीं चन्द्रशेखरभक्तादिभञ्जनायै नमः। ॐ ऐं ह्रीं श्रीं सर्वोपविनिर्मुक्तचैतन्यायै नमः। ॐ ऐं ह्रीं श्रीं नामपारायणाभीष्टफलदायै नमः। ॐ ऐं ह्रीं श्रीं सृष्टिस्थितितिरोधानसङ्कल्पायै नमः। ॐ ऐं ह्रीं श्रीं श्रीषोडशाक्षरीमन्त्रमज्जगायै नमः। ॐ ऐं ह्रीं श्रीं अनाद्यन्तस्वयंभूतदिव्यमूर्तये नमः। ॐ ऐं ह्रीं श्रीं भक्तहंसपर्यामुख्यवियोगायै नमः। ॐ ऐं ह्रीं श्रीं मातृमण्डलसंयुक्तललितायै नमः। ॐ ऐं ह्रीं श्रीं भण्डदैत्यमहासत्त्वनाशनायै नमः। ॐ ऐं ह्रीं श्रीं शूरभण्डशिरच्छेदनिपुणायै नमः। ॐ ऐं ह्रीं श्रीं धात्रच्युतसुराधीशसुखदायै नमः। ॐ ऐं ह्रीं श्रीं चण्डमुण्डनिशुम्भादिखण्डनायै नमः। ॐ ऐं ह्रीं श्रीं रक्ताक्षरक्तजिह्वादिशिक्षणायै नमः। ॐ ऐं ह्रीं श्रीं महिषासुरदौर्वीर्यनिग्रहायै नमः। ॐ ऐं ह्रीं श्रीं अभ्रकेशमहोत्साहकारणायै नमः। ॐ ऐं ह्रीं श्रीं महेशयुक्तनटनातत्परायै नमः। ॐ ऐं ह्रीं श्रीं निजभर्तृमुखाम्बोजचिन्तनायै नमः। ॐ ऐं ह्रीं श्रीं वृषभध्वजविज्ञानभावनायै नमः। ॐ ऐं ह्रीं श्रीं जन्ममृत्युजरारोगभञ्जनायै नमः। ॐ ऐं ह्रीं श्रीं विधेयमुक्तविज्ञानसिद्धिदायै नमः। ॐ ऐं ह्रीं श्रीं कामक्रोधादिषड्वर्गनाशनायै नमः। ॐ ऐं ह्रीं श्रीं राजराजार्चितपदसरोजायै नमः। ॐ ऐं ह्रीं श्रीं सर्ववेदान्तसंसिद्धसुतत्वायै नमः। ॐ ऐं ह्रीं श्रीं श्रीवीरभक्तविज्ञाननिधानायै नमः। ॐ ऐं ह्रीं श्रीं अशेषदुष्टधनुजसूदनायै नमः। ॐ ऐं ह्रीं श्रीं साक्षात् श्रीदक्षिणामूर्तिमनोज्ञायै नमः। ॐ ऐं ह्रीं श्रीं हयमेधाग्रसम्पूज्यमहिमायै नमः। ॐ ऐं ह्रीं श्रीं दक्षप्रजापतिसुधावेषाढ्यायै नमः। ॐ ऐं ह्रीं श्रीं सुमबाणेषुकोदण्डमण्डितायै नमः। ॐ ऐं ह्रीं श्रीं नित्ययौवनमाङ्गल्यमङ्गलायै नमः। ॐ ऐं ह्रीं श्रीं महादेवसमायुक्तलीलायै नमः। ॐ ऐं ह्रीं श्रीं महादेव रथौत्सुक्यमहादेव्यै नमः।